नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् पत् मैकुण्डवर्दिद अम्बोजयो अम्बोजयोनिरसजत्खिल जीवदेहान् स्थाणूनि बूर्हमयानि तदा जातिर्मनुष्यनिवकान् अपि देवभेदान् मिथ्याग्रहास्मि मतिरागविको बीतिः अत्यानवृत्तिमिति पञ्चविदांस सृष्ट्वा उद्दामतामस दूनक तेने त्वदीयचरणस्मरणम् विशुद्ध्यै तावत् ससर्ज मनसा सनगम् सनन्दम् भूयः सनातनमुनिम् च सनक् कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाका तोल्पादभक्तिरसिका जगृन्नवाणीम् तावल् प्रगोपमुदिदम् प्रदिरुन्धतोऽस्य ब्रूमध्यतो जनिमृडो भवदे गदेशः नामानि मे कुरुपटानि च हाविरिञ्चेति आदौ रुरोद किल तेन स एकादशा च विभिन्नरूपम् रुद्रम् विदाय दयिता वनिता च दत्त्वा वन्द्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरम् तम् रुद्राभिषिष्टभयदाकृति रुद्रसङ्घ सम्भूर्यमाण भुवनत्रयबीदचेदाः मा प्रजाः सृज तबच्चर मङ्गलायेति चष्ट तम् तस्यादसर्गरसिकस्य मरीचिरत्रीः तत्रा गिराः पुलः पुलस्त्यः अङ्गादजायद भृगुच्च वसिष्ठदच्छौ भगवान् भवदङ्ग्रिदासक धर्मादिकानपिसृजन्नद कर्दमम् च वाणीम् विदाय विधिरङ्गज सङ्कुलोऽभूत् तुद्बोधितैः सनगदक्ष मुगैस्तनूजैः उद्बोधितच्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्छ दुराननोऽसौ पुत्रेषु तेषु विनिदाय सर्गवृद्धिम् अप्रानुवंस्तव पदाम्बुजमासीदोऽभूद् जानन्नुपायमददेहमजोविभज्य शी पुंसमाभावममव जन्मनु तद्वदुभ्याम् ताभ्याम् च मानुष कुलानि विवर्धयन्स्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् नारायणा अखिलगुरो भगवन् नमस्ते हरे कृष्णा गुरुवायुरप्पा